अधीत्य बाल्यं जगतां पदे त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सावनम् उत्सवेन प्रावर्तता गोकर्णपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेऽवतीर्णः तदेव देवारपदास्तदायत् कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीरामनाम्नः स्वसखस्य वाचा मोदादगादेनुककाननं त्वम् उत्तालताली निवहेत्वदुक्त्या बलेन दूतेत बलेन दोर्भ्यां मृदुःकरच्चाभ्यपदत्पुरस्तात् फलोत्करो धेनुकदानवोऽपि समुद्यतो धेनुकपालनेऽहं कथं वदं दैनुकमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौघयोद्धारमजीघनस्त्वम् तदीयभृत्यानपि जम्बुगत्वे नोपागतान् अग्रजसंयुतस्त्वं जम्बूफलानीव तदा निरास्तः तालेषु केलन् भगवन्निरास्तः विनिघ्नति त्वय्यत जम्बुकौघं स नाम गत्वाद्वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धं व्यदितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमध्येति सुरेर्नुतस्त्वं सत्यं फलं जातमिहेतिहासी बालैः समं तालफलान्यभुङ्क्ताः मधुद्रवसृन्धि बृहन्ति तानि फलानि मेदो भरभृन्धि भुक्त्वा तृप्तैश्च तृप्तैर्भवनं फलौघं वहद्भिरागाः खलु बालकैस्त्वं हतो हतो धेनुक इत्युपेत्य फलान्यदद्भिर्मधुरानि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।